ओम श्री गणेशाय नमः। ओम श्री सांब सदाशिवाय नमः। अथ श्री शिवमहिम्न स्तोत्रम्। ओम महिम्नः पारं ते परमविदुषो यद्य सद्रसी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णान् ममापेशस्तोत्रे हरनिरपवादः परिकरः। अतीतः वन्थानं तव च महिमावाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवतः। तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता। तवैश्वर्यं यत्त जगदुदयरक्ष्या प्रलयकृत्। त्रयीवस्तुं व्यस्तं त्रिशिषु गुणभिन्नाशु तनुषु। अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः। किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम्। किमाधारो धाता सृजति किमुपादान इति च। अतर्कैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः। कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम्। अजन्मानो लोकाः किमवयववन्तोऽपि जगताम्। अधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद्भुवनजनने कः परिकरो। यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति। प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां। नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्ष्यः खट्वाङ्गं परशुरजिनं भस्मफणिनः। कपालं चेतीय तव वरदतन्त्रोपकरणम्। सुरास्तां तां वृद्धिं दधति तु भवद्भूप्रणिहिताम्। न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदम्। परो ध्रुव्याध्रुवे जगति गदति व्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव। स्तुवञ्जिह्ने मे त्वां न खलु ननु धृष्टामुखरता। तवैश्वर्यं यत्नाद्यदुपरि विरञ्चिर्हरिरधः। परिच्छेतुं यातावनिलमनलस्कन्धवपुषः। ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत्। स्वयं तस्थेताभ्यां तव किमु न वृत्तिर्न फलति।
अयत्नादापाद्य त्रिभुवनमवैरव्यतिकर दशास्यो यद्बाहून् भृतर्णकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्ते त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वय्यासे ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रेवाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरे त्वच्चरणयोः न कस्याप्युन्नत्ये भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयन विषं संहृतवतः सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यन्निसत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्यः परिभवः महीपादाघातात् व्रजति सहसां संशयपदम् पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्दौस्थ्यं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता नमो नेदिष्ठाय प्रियवरदविष्ठाय च नमः नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः असितिगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरुशाखालेखनी पत्रमुर्वी लिखित यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति महेशान्नापरो देवो महिम्नो नापरास्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः पदम् हर हर महादेव इति शिवमहिम्नस्तोत्रम् ॐ अथ श्री शिवमहिम्नस्तोत्रम् ॐ महिम्नः पारं ते परमविदुषो यद्य सद्रसी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृणान् ममापेशस्तोत्रे हरनिरपवादः परिकरः अतीतः वन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः
मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्त जगदुदयरक्ष्या प्रलयकृत् त्रयीवस्तुं व्यस्तं त्रिशिषु गुणभिन्नाशु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्कैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम् अजन्मानो लोकाः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीसो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्ष्यः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीय तव वरदतन्त्रोपकरणम् सुरास्तां तां वृद्धिं दधति तु भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रुव्याध्रुवे जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिह्ने मे त्वां न खलु ननु धृष्टामुखरता तवैश्वर्यं यत्नाद्यदुपरि विरञ्चिर्हरिरधः परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमु न वृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहून् भृतर्णकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्ते त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वय्यासे ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रेमाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरे त्वच्चरणयोः न कस्याप्युन्नत्ये भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं संहृतवतः
सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः स पश्यन्नि सत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्यः परिभवः महीपादाघातात् व्रजति सहसां संशयपदम् पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्दौस्थ्यं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता नमो नेदिष्ठाय प्रियवरदविष्ठाय च नमः नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमतिसर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः असितिगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरुशाखालेखनी पत्रमुर्वी लिखित यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति महेशान्नापरो देवो महिम्नो नापरास्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः पदम् हर हर महादेव इति शिवमहिम्नस्तोत्रम् ॐ अथ श्री शिवमहिम्नस्तोत्रम् ॐ महिम्नः पारं ते परमविदुषो यद्य सद्रसी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वः स्वमतिपरिणामावधिगृणान् ममापेशस्तोत्रे हरनिरपवादः परिकरः अतीतः वन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्त जगदुदयरक्ष्या प्रलयकृत् त्रयीवस्तुं यस्तं त्रिशिषु गुणभिन्नाशु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्कैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम्
अजन्मानो लोकाः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनाद्रेत्य भवति अनीसो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्ष्यः खट्वाङ्गं परसुरजिनं भस्मफणिनः कपालं चेतीय तव वरदतन्त्रोपकरणम् सुरास्तां तां ऋद्धिं दधति तु भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिह्ये मे त्वां न खलु ननु धृष्टा मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरञ्चिर्हरिरधः परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमु न वृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहून् भृतरणकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्ते त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वय्यासे ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रेवाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरे त्वच्चरणयोः न कस्याप्युन्नत्ये भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं संहृतवतः सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यन्निसत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्यः परिभवः महीपादाघातात् व्रजति सहसां संशयपदम् पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्दौस्थ्यं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता नमो नेदिष्ठाय प्रियवरदविष्ठाय च नमः नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः
बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः। जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः। प्रबलतमसे तत्संहारे हराय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। असितिगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरुशाखालेखनी पत्रमुर्वी लिखित यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति त्वं गुरोः पदम्। हर हर महादेव इति शिवमहिम्नस्तोत्रम्। ॐ अथ श्री शिवमहिम्नस्तोत्रम्। ॐ महिम्नः पारं ते परमविदुषो यद्य सद्रसी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णान् ममापेशस्तोत्रे हरनिरपवादः परिकरः। अतीतः वन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता। तवैश्वर्यं यत्त जगदुदयरक्ष्या प्रलयकृत् त्रयीवस्तुं यस्तं त्रिशिषु गुणभिन्नाशु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः। किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च। अतर्कैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम्। अजन्मानो लोकाः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्ष्यः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीय तव वरदतन्त्रोपकरणम्। सुरास्तां तां ऋद्धिं दधति तु भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं
परोध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिह्ये मे त्वां न खलु ननु धृष्टा मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरञ्चिर्हरिरधः परिच्छेतुं यातावनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमु न वृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहून् भृतरणकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्ते त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गोष्ठशिरसि प्रतिष्ठा त्वय्यासे ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रेवाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः न कस्याप्युन्नत्ये भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं संहृतवतः सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः स पश्यन्निसत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्यः परिभवः महीपादाघातात् व्रजति सहसां संशयपदम् पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्दौस्थ्यं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता नमो नेदिष्ठाय प्रियवरदविष्ठाय च नमः नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः असितिगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरुशाखालेखनी पत्रमुर्वी लिखित यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति महेशान्नापरो देवो महिम्नो नापरास्तुतिः अघोरान्नापरो मन्त्रो नास्ति त्वत्त्वं गुरोः पदम् हर हर महादेव इति शिवमहिम्नस्तोत्रम् ॐ अथ श्री शिवमहिम्नस्तोत्रम् ॐ महिम्नः पारं ते परमविदुषो यद्य सद्रसि स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः
अथावाच्यः सर्वः स्वमतिपरिणामावधिगृणान् ममापेशस्तोत्रे हरनिरपवादः परिकरः अतीतः वन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्त जगदुदयरक्ष्या प्रलयकृत् त्रयीवस्तुं व्यस्तं त्रिशिषु गुणभिन्नाशु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्कैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगताम् अजन्मानो लोकाः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्ष्यः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीय तव वरदतन्त्रोपकरणम् सुरास्तां तां वृद्धिं दधति तु भवद्भूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रुव्याध्रुवे जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिह्ये मे त्वां न खलु ननु धृष्टा मुखरता तवैश्वर्यं यत्नाद्यदुपरि विरञ्चिर्हरिरधः परिच्छेतुं याता वनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयात् स्वयं तस्थेताभ्यां तव किमु न वृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहून् भृतरणकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्ते त्रिपुरहरविस्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः
अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासे ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रेवाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरे त्वच्चरणयोः न कस्याप्युन्नत्ये भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं संहृतवतः सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्थानेव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः स पश्यन्निसत्त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वसि सुपथ्यः परिभवः महीपादाघातात् व्रजति सहसां संशयपदम् पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्योर्दौस्थ्यं यात्यनिभृतजटाताडिततटा जगद्रक्ष्यायै त्वं नटसि ननु वामेव विभूता नमो नेदिष्ठाय प्रियवरदविष्ठाय च नमः नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः जनसुखकृते सत्तोद्रिक्तौ मृडाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः असितिगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरुशाखालेखनी पत्रमुर्वी लिखित यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति त्वं गुरोः पदम् हर हर महादेव इति शिवमहिम्नस्तोत्रम्। ॐ